ओर्वयम् वयम् ध्रोर्वामः धूपमाग्रापयामि। ॐ उद्भेत्यस्वजातवेधा भग्निम् नररुचिम् मम पशोगश्च मह्यमावहदेवरम् दधिशो दिशा मानो इगुंसेर्जातवेदो गामश्वम् पुरुषम् जगदे अभिव्रदक्ष्ण आदिभिश्रिया माम् परिपादय। अवाहितसर्वाभ्यो देवताभ्यो नमो नमः। ललिता परमेश्वर्यै नमः। महालक्ष्मी नमः। धूपमाग्रापयामि प्रत्यक्षदीपम् दर्शयामि धूपदीपानन्तरम् आसमीयम् समर्पयामि। ॐ भूर्भुवस्वः सत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। देवसवितः प्रत्वा सत्यम् स्वर्गेण ऋतन्त्वा सत्येन परिषन्तामि अमृतम् भवतो अमृतोपस्तर्णमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्याणाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे स्वाहा। महागणपतये नमः। दुर्गापरमेश्वर्यै नमः। महालक्ष्म्यै नमः। सरस्वत्यै नमः। कुलदेवताभ्यो नमो नमः। इष्टदेवताभ्यो नमो नमः। ग्रामदेवताभ्यो नमो नमः। साम्भपरमेश्वराय नमः। आवाहितसर्वाभ्यो देवताभ्यो नमो नमः। ललितामहात्रिपुरसुन्दर्यै नमः। गुडगुलपानकम् मुद्गभक्षविशेषम् कदलीफलानि नारिकेलकण्ठद्वयम् काश्मीरफलानि नारङ्गफलानि एतत्सर्वम् अमृतम् महानेवेद्यम् नारिकेलतीर्थम् महानेवेद्यम् निवेदयामि। नैवेद्यानन्तरम् आचमनीयम् समर्पयामि। मध्ये मध्ये अमृतपानीयम् समर्पयामि। अमृतापिधानमसि आचमनीयम् समर्पयामि। भोद्भवस्वः भोगे फलसमायुक्तम् नागवल्ये धनेर्जितम् कर्पूरचूर्णसंयुक्तम् ताम्भूलम् प्रतिगृह्यताम् पूगीफलताम्भूलम् समर्पयामि। समस्तोपचारान् समर्पयामि।